अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य पुरन्दरऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकम् मम केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमकुटं फणिं चित्रं कफाधिकरसंमेरुं चैव प्रदक्षिणम् केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरम्। कवचम् चित्रवर्णः शिरः पातु फालं मे धूम्रवर्णकः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभो द्विभुजं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः बाहु पातु सुरश्रेष्ठः कुक्षिं पातु महोरगः सिंहासनकटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी च प्रकोपनः पातु पादौ च मे रौद्रः सर्वाङ्गं रविमर्दकः इदं च कवचं दिव्यं सर्वरोगविनाशनं सर्वदुःखविनाशं च सत्यमेतन्न संशयः। अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य पुरन्दरऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकम् मम केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव
वैडूर्यमकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवा प्रदक्षिणम् केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरम् कवचम् चित्रवर्णः शिरः पातु फालं मे धूम्रवर्णकः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभो द्विभुजं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः बाहु पातु सुरश्रेष्ठः कुक्षिं पातु महोरगः सिंहासनकटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी च प्रकोपनः पातु पादौ च मे रौद्रः सर्वाङ्गं रविमर्दकः इदं च कवचं दिव्यं सर्वरोगविनाशनं सर्वदुःखविनाशं च सत्यमेतन्न संशयः ॐ अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य पुरन्दरऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकम् मम केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवा प्रदक्षिणम् केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरम् कवचम् चित्रवर्णः शिरः पातु फालं मे धूम्रवर्णकः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभो द्विभुजं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः बाहु पातु सुरश्रेष्ठः
कुक्षिं पातु महोरगः सिंहासनकटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी च प्रकोपनः पातु पादौ च मे रौद्रः सर्वाङ्गं रविमर्दकः इदं च कवचं दिव्यं सर्वरोगविनाशनं सर्वदुःखविनाशं च सत्यमेतन्न संशयः ॐ अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य पुरन्दर ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकम् मम केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमकुटं फणिं चित्रं कफाधिकरसंमेरुं चैव प्रदक्षिणम् केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरम् कवचम् चित्रवर्णः शिरः पातु फालं मे धूम्रवर्णकः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभो द्विभुजं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः बाहु पातु सुरश्रेष्ठः कुक्षिं पातु महोरगः सिंहासनकटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी च प्रकोपनः पातु पादौ च मे रौद्रः सर्वाङ्गं रविमर्दकः इदं च कवचं दिव्यं सर्वरोगविनाशनं सर्वदुःखविनाशं च सत्यमेतन्न संशयः ॐ अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य पुरन्दर ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकम्
मम केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमकुटं फणिं चित्रं कफाधिकरसंमेरुं चैव प्रदक्षिणम् केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरम्। कवचम्। चित्रवर्णशिरः पातु फालं मे धूम्रवर्णकः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभो द्विभुजं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः बाहु पातु सुरश्रेष्ठः कुक्षिं पातु महोरगः सिंहासनकटिं पातु मध्यं पातु महासुरः ऊरु पातु महाशीर्षो जानुनी च प्रकोपनः पातु पादौ च मे रौद्रः सर्वाङ्गं रविमर्दकः इदं च कवचं दिव्यं सर्वरोगविनाशनं सर्वदुःखविनाशं च सत्यमेतन्न संशयः। ॐ अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य पुरन्दरऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकम् मम केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमकुटं फणिं चित्रं कफाधिकरसंमेरुं चैव प्रदक्षिणम् केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं
देवं ध्वजाकारं ग्रहेश्वरम् कवचम् चित्रवर्णः शिरः पातु फालं मे धूम्रवर्णकः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभो द्विभुजं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः बाहु पातु सुरश्रेष्ठः कुक्षिं पातु महोरगः सिंहासनकटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी च प्रकोपनः पातु पादौ च मे रौद्रः सर्वाङ्गं रविमर्दकः इदं च कवचं दिव्यं सर्वरोगविनाशनं सर्वदुःखविनाशं च सत्यमेतन्न संशयः इति पद्मपुराणे केतुकवचं सम्पूर्णम्।